खलु तत्सवितुर्वरेण्यम् रूपं हि मण्डलमृचोदतनुर्यजोंषि सामान्यस्य किरणाप्रभवादिहेतुं ब्रह्महरात्मकमलक्ष्यमचिन्त्य रूपम् प्रातर्नमामि तरणिम् तनुवाङ्मनोभि सुरैर्नुतमर्चितं च सृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशिक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानो प्रातःकाले पठेत् यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् परं सुखमवाप्नुयात् ओ ह्री सूर्याय नमः भगवते सूर्याय नमः ॐ ह्रीं घृणीसूर्याय नमः ॐ ह्रीं घृणीसूर्य आदित्यं श्रीः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ घृणीसूर्य आदित्यो नमः ॐ सूर्याय नमः ॐ ह्रां ह्रीं सः सूर्याय नमः खं खं खोल्काय नमः ॐ ह्रीं तिग्मरश्मये आरोग्यदाय स्वाहा भास्करायजगद्भत्रे रवये सर्वसाक्षिणे त्वचामीकराभाय त्रिलोकी चक्षुपे नमः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोस्मि जय सूर्याय देवाय तमोहन्त्रे विवस्वते जयप्रदाय सूर्याय भास्कराय नमोऽस्तु ते ग्रहोत्तमाय देवाय जयकल्याणकारिणे जयपद्मविकासाय बुधरूपाय ते नमः जयदीप्तिविधानाय जयशान्तिविधायिनी तमुघ्नाय जयायैव अजिताय नमो नमः जयार्कजयदीप्तिशा सहस्रकिरणोज्वल जयनिर्मितलोकस्त्वमम् जितय नमो नमः गायत्री देहरूपाय सवित्री दयिताय च धारधराय सूर्याय मार्ताण्डाय नमो नमः धारधराय सूर्याय मार्ताण्डाय नमो नमः प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोधतनुर्यजूंषि सामान्यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामितरणिं तनुवाङ्मनोभि ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च सृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोकलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातःकाले पठेत्तु यः स सर्वव्याधिनिर्मुक्त परं सुखमवाप्नुयात् परं सुखमवाप्नुयात् ॐ ह्रीं सूर्याय नमः ॐ नमो भगवते सूर्याय नमः ं ह्रीं घृणीसूर्याय नमः ॐ ह्रीं घृणीसूर्य आदित्यं श्रीः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः आदित्यों नमः ॐ भृणीसूर्याय नमः ॐ ह्रां ह्रीं सः सूर्याय नमः ॐ हं खं खं खोल्काय नमः तिग्मरस्मये आरोग्यदाय स्वाहा भास्करायजगद्भे रवये सर्वसाक्षिणे त्वचामीकराभाय त्रिलोकी चक्षुपे नमः जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोस्मि जय जयसूर्याय देवाय तमोहन्त्रे विवस्वते जयप्रदाय सूर्याय भास्कराय नमोऽस्तुते ग्रहोत्तमाय देवाय जयकल्याणकारिणि पद्मविकासाय, बुधरूपाय ते नमः जय जयशान्तिविधायिनी तमुघ्नाय जयायैव अजिताय नमो नमः जयार्कजयदीप्तीशा सहस्रकिरणोज्वल जयनिर्मितलोकस्त्वमं जितया नमो नमः गायत्री देहरूपाय सवित्री दयिताय च धारधराय सूर्याय मार्ताण्डाय नमो नमः धारधराय सूर्याय मार्ताण्डाय नमो नमः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोधतनुर्यजूंषि सामान्यस्य किरणा प्रभवादिहेतुं ब्रह्महरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्मनोभि सुरैर्नुतमर्चितं च सृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशिक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातःकाले पठेत् तु यः स सर्वव्याधिनिर्मुक्तपरं सुखमवाप्नुयात् परं सुखमवाप्नुयात् ओ ह्री सूर्याय नमः भगवते सूर्याय नमः ॐ ह्रीं घृणीसूर्याय नमः ॐ ह्रीं घृणीसूर्य आदित्यं श्रीः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः ॐ घृणीसूर्य आदित्यों नमः ॐ भृणीसूर्याय नमः ॐ ह्रां ह्रीं सः सूर्याय नमः खं खं कोल्काय नमः ॐ ह्रीं तिग्मरश्मये आरोग्यदाय स्वाहा जगद्दत्रे रवये सर्वसाक्षिणे त्वचामीकराभाय त्रिलोकी चक्षुपे नमः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोस्मि जय सूर्याय देवाय तमोहन्त्रे विवस्वते जयप्रदाय सूर्याय भास्कराय नमोस्तु ते ग्रहोत्तमाय देवाय जयकल्याणकारिणे जयपद्मविकासाय बुधरूपाय ते नमः जयदीप्तिविधानाय जयशान्तिविधायिनी तमुघ्नाय जयायैव अजिताय नमो नमः जयार्क जय दीप्तिशा ज्वला। निर्मित जयनिर्मितलोकस्त्वमम् जितय नमो नमः गायत्री देहरूपाय सवित्री दयिताय च धारधराय सूर्याय मार्ताण्डाय नमो नमः धारधराय सूर्याय मार्ताण्डाय नमो नमः प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोधतनुर्यजूंषि सामानियस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मकमलक्ष्यमचिन्त्यरूपम् प्रातर्नमामि तरणिं तनुवाङ्मनोभि ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च सृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोकलनात्मककालमूर्तिं का गोकण्ठबन्धनविमोचनमादिदेवं श्लोकत्रयमिदं भानो प्रातःकाले पठेत्तु यः स परं सुखमवाप्नुयात् परं सुखमवाप्नुयात् ॐ ह्रीं सूर्याय नमः ॐ नमो भगवते सूर्याय नमः ॐ ह्रीं घृणीसूर्याय नमः ॐ ह्रीं घृणीसूर्य आदित्यं श्रीः ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः सूर्य आदित्यों नमः ॐ सूर्याय नमः ॐ ह्रां ह्रीं सह सूर्याय नमः ॐ हं खं खं खोल्काय नमः ग्मरस्मये आरोग्यदाय स्वाहा भास्करायजगद्भत्रे रवये सर्वसाक्षिणे त्वचामीकराभाय त्रिलोकी चक्षुपे नमः जपाकुसुमसङ्काशम् काश्यपेयं महाद्युतिं तमोरिं सर्वपापग्नं प्रणतोस्मि दिवाकरं जयसूर्याय देवाय तमोहन्त्रे विवस्वते जयप्रदाय सूर्याय भास्कराय नमोऽस्तुते ग्रहोत्तमाय देवाय जयकल्याणकारिणि पद्मविकासाय, बुधरूपाय ते नमः जय शान्तिविधायिने तमुघ्नाय जयायैव अजिताय नमो नमः जयार्कजयदीप्तीशा सहस्रकिरणोद्वला जयनिर्मितलोकस्त्वमं जितया नमो नमः गायत्री देहरूपाय सवित्री दैतायि च धारधराय सूर्याय मार्ताण्डाय नमो नमः धारधराय सूर्याय मार्ताण्डाय नमो नमः